श्रवणोपमो भवति यो लाजैर्यजति स यशोवान् भवति स मेधावान् भवति यो मोदकसहस्रेण यजतवाञ्छितफलमवाप्नोति यस्साध्यसमिद्भिर्यजति स सर्वल्लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वे भवति सूर्यग्रहे महानद्यां प्रतिमासंविधौ वा जप्त्वा सिद्धमन्त्रो भवति महाविघ्नात् प्रमुच्यते महादोषात् प्रमुच्यते महापापात् प्रमुच्यते महाप्रत्यवायात् प्रमुच्यते स सर्वविद्भवति स सर्वविद्भवति यजेमं वेद ॐ शान्तिः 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 ॐ हिरण्यवर्णां हरणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीः यस्यां हिरण्यं विन्देजं तामश्वं पुरुषानहम् अश्वपूर्वां रथमद्यां हस्तिनाहारप्रबोधिनीं श्रियं देवीमपक्वजे श्रीर्मा देवी जुषताम् कां सुस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं दृग्धां कर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपक्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽभिजातो वनस्पतिस्तववृक्षोतबिल्वः तस्य फलानि तपसानुगन्तमाजान्तराजाश्च पाप्या अलक्ष्मीः उपैतु मां देवसखः कीर्तिष्टमणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिर्ददातु मे क्षुत्पिपासामलां ज्येष्ठां लक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वान्निर्णतमे गृहात् गन्धद्वारान्तरादर्शान्वितपुष्टां परेषिणीं ईश्वरीं सर्वभूतानां तामिहोपक्वये श्रियम् मनसः काममाभूतिं वाचः सत्यमशीमहि पशूनां रूपमन्नस्समयश्रीश्रयतां यशः कर्तमेन प्रजाभूतामयि सम्भवकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपस्तुदन्तस्निग्धानि चिक्रीतपसमे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रां यत्करणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीः यस्यां हिरण्यप्रभूतं गावोदास्योऽश्वान् विन्देजं पुरुषादहम् यशुचिप्रयतो भूत्वा दुहिया आराज्यमन्वहम् श्रियः श्रीकामः सततन्तवेद महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीं प्रचोदयात् ॐ पद्मानने पद्मभूरो पद्माक्षी पद्मसंभवे मां भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायै गोदायै धनदायै महाधने धनं मे दिशतां देवी सर्वकामाः श्रेहि मे पद्मासने पद्मवि पद्मपद्मे पद्मप्रिये पद्मलताक्षी विप्रप्रिये विश्वमनोनुकूले त्वत्पादपद्मं मयि सन्निधत्स्व पुत्रपौत्रधनं धान्यं हस्तस्यादिगमे रथं प्रजानां भवसि माता आयुष्मन्तं करोतु मां धनमग्निर्धनं वायुर्धनं सूर्यो धनं वसुः धनमिन्द्रो बृहस्पतिर्धनमश्नुते वैनतेजसोमं पिब पुत्रः सोमः न क्रोधो न च मात्सर्यो न लोभो न शमामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत्सदा वर्षन्तु ते विभावरिदिवो अभ्यस्य विद्युतः रोहन्तु सर्वबीजान्यतब्रह्मद्विशोचनी या सा पद्मा संस्था विपुलतटिकटी पद्मपत्रायताक्षी गम्भीरावर्तनाभिस्तनभरणमिता शुभ्रवस्तोत्तरीया लक्ष्मीर्दिव्यैर्वजैन्द्रैर्मणिगणखचितैः स्नापिता हेमकुण्डैः नित्यं सा पद्महस्ता मम वसतु गृहे सर्वमाङ्गल्ययुक्ता लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनिताल्लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविमलं ब्रह्मेन्द्रगङ्गाधरां तां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां लक्ष्मीर्मोक्षलक्ष्मीर्जयलक्ष्मी सरस्वती श्रीलक्ष्मीर्वरलक्ष्मीश्च प्रसन्नवरद सर्वदा वराङ्कुशौपाशमतीतिमुद्रां करैर्वहन्तीं कमलायनस्तां पालार्ककोटिप्रभिदां त्रिनेत्रां भजे माहमाद्यं जगदीश्वरीं तां सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये